ఉన్న బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకే మేము కొంటాం. శర్మ గోల్డ్ కంపెనీ. అస్య శ్రీ సుబ్రహ్మణ్య షోడశనామ స్తోత్ర మహామంత్రస్య అగస్త్యో భగవాన్ ఋషిః అనుష్ఠుప్ ఛందః సుబ్రహ్మణ్యో దేవతా మమేష్ట సిద్ధ్యర్థే జపే వినియోగః. షడ్వక్త్రం శిఖివాహనం త్రినయనం చిత్రాంబరాలంకృతం శక్తిం వజ్రమసిం త్రిశూలమభయం ఖేటం ధనుశ్చక్రకం పాశం కుక్కుటమంకుశం చ వరదం హస్తైర్దధానం సదా ధ్యాయేదీప్సితసిద్ధిదం శివసుతం స్కందం సురారాధితం. ప్రథమో జ్ఞానశక్త్యాత్మా ద్వితీయః స్కంద ఏవ చ అగ్నిగర్భస్మృతీయస్తు బాహులేయశ్చతుర్థకః గాంగేయః పంచమః ప్రోక్తः షష్ఠः శరవణోద్భవः సప్తమः కార్తికేయశ్చ కుమారశ్చాష్టమస్తథా నవమः షణ్ముఖः ప్రోక్తः తారకారిः స్మృతో దశ ఏకాదశశ్చ సేనానిः గుహో ద్వాదశ ఏవ చ త్రయోదశో బ్రహ్మచారీ శివతేజశ్చతుర్దశः క్రౌంచధారీ పంచదశः షోడశ శిఖివాహనः షోడశైతాని నామాని యో జపేత్ భక్తి సంయుతః బృహస్పతి సమో భూత్వా తేజసా బ్రహ్మణం సమః కన్యార్థీ లభతే కన్యాం జ్ఞానార్థీ జ్ఞానమాప్నుయాత్ విద్యార్థీ లభతే విద్యాం ధనార్థీ ధనమశ్నుతే. యద్యత్ ప్రార్థయతే మర్త్యః తత్సర్వం లభతే ధ్రువం. యద్యత్ ప్రార్థయతే మర్త్యః తత్సర్వం లభతే ధ్రువం. తత్సర్వం లభతే ధ్రువం. తత్సర్వం లభతే ధ్రువం. అస్య శ్రీ సుబ్రహ్మణ్య షోడశనామ స్తోత్ర మహామంత్రస్య అగస్త్యో భగవాన్ ఋషిః అనుష్ఠుప్ ఛందః సుబ్రహ్మణ్యో దేవతా మమేష్ట సిద్ధ్యర్థే జపే వినియోగః. షడ్వక్త్రం శిఖివాహనం త్రినయనం చిత్రాంబరాలంకృతం శక్తిం వజ్రమసిం త్రిశూలమభయం ఖేటం ధనుశ్చక్రకం పాశం కుక్కుటమంకుశం చ వరదం హస్తైర్దధానం సదా ధ్యాయేదీప్సితసిద్ధిదం శివసుతం స్కందం సురారాధితం.
षष्ठ्येकादशश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पतिसमो भूत्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते अस्य श्री सुब्रह्मण्य षोडशनामस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्टसिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पतिसमो भूत्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी
अनुष्टुप् सुब्रह्मण्यो देवता ममेष्टसिद्ध्यर्थे जपे विनियोगः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतम् शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पतिसमो भूत्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते अस्य श्री सुब्रह्मण्य षोडशनामस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्टसिद्ध्यर्थे जपे विनियोगः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतम् शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः
दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पतिसमो भूत्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते अस्य श्री सुब्रह्मण्य षोडशनामस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्टसिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पतिसमो भूत्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुयात्
अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्टसिद्ध्यर्थे जपे विनियोगः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेद्भक्तिसंयुतः बृहस्पतिसमो भूत्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम्। अस्य श्री सुब्रह्मण्य षोडशनामस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्टसिद्ध्यर्थे जपे विनियोगः। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः
षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पतिसमो भूत्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम् अस्य श्री सुब्रह्मण्य षोडशनामस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्टसिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पतिसमो भूत्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् यद्यत् प्रार्थयते मर्त्यः तत्
शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतिस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पतिसमो भूत्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते अस्य श्री सुब्रह्मण्य षोडशनामस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्टसिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतिस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः
छन्दः सुब्रह्मण्यो देवता ममेष्टसिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः